श्रीमद् वाल्मीकि रामायणं अयोध्याकाण्डं द्वात्रिंशः सर्गः। सीतारामाभ्यां वितीर्ण रत्नाभरणः सुयज्ञस्तेभ्यो मंगलाशिषो युयोज। रामादिष्टो लक्ष्मणोऽगस्त्य पुत्रादिभ्यः कौशेयाभरणादीनि व्यतरत्। भार्या प्रेरित त्रिजटो नाम ऋषिः प्राप्य रामं धनं ययाचे। दंड प्रक्षेपावाधि विद्यमान गवीनां दाने रामेण प्रतिज्ञाते अनेक सहस्र गवीर विजित्य जग्राह। रामस्तमक्षम अयद्धर्म बलो पार्जित धनेन सुहृज्जनं च युयोज। ततः शासनमाज्ञाय भ्रातुः प्रियकरं हितं गत्वा स प्रविवेशाशु सुयज्ञस्य निवेशनं तं विप्रमज्ञगारस्थं वन्दित्वा लक्ष्मणो ब्रवीत् सखेभ्यः गच्छ पश्यत्वं वेश्मदुष्करकारिणः। ततः सन्ध्यामुपास्थाय गत्वा सौमित्रिणा सह रुद्धं स प्राविशल्लक्ष्म्या रम्यं रामनिवेशनं तमागतं वेदविदं प्राञ्जलिः सीतया सह। सुयज्ञमवि अभिचक्राम राघवोऽग्निमिवार्चितम् दातरूपमयैः मुख्यैरङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत्। सुयज्ञं स तदोवाच रामसीता प्रचोदितः हारं च हेमसूत्रं च भार्यायै सौम्य हारय। रशनां नाचातसा सीता दातुमिच्छति ते सखी। अङ्गदानि च चित्राणि केयूराणि शुभानि च प्रयच्छति सखी तुभ्यं भार्यायै गच्छति वनम्। पर्यङ्कमग्र्या अग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वैदेही प्रतिष्ठापयितुं त्वयि तमपि इच्छति वैदेही प्रतिष्ठापयितुं त्वयि। शत्रुञ्जयो नाम मातुलोऽयं ददौ मम तं ते निष्कसहस्रेण ददामि द्विज पुङ्गव। इत्युक्तः स तु रामेण सुयज्ञः प्रतिगृह्यत। रामलक्ष्मणसीतानां प्रयुयोजाशिषः शिवाः। अथ भ्रातरमव्यग्रं पितरा प्रियरामप्रियं वदं सौमित्रीं तमुवाचेदं ब्रह्मेव त्रिदशेश्वरम्। अगस्त्यं कौशिकं चैव तावुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः सस्यमिवाम्भुभिः। तर्पयस्व महाबाहो गोसहस्रेण राघव सुवर्णरजतैः चैव मणिभिश्च महाधनैः। कौसल्यां च आशीर्भिर् भक्तः पर्युपतिष्ठति। आचार्यस्तै तैत्तिरीयानाम् अभिरूपश्च वेदवित्। तस्य यानं च दासीश्च सौमित्रे सम्प्रदापय। कौशेयानि च वस्त्राणि यावत् तुष्यति सद्विजः। सूतश्चित्ररथश्चार्यः सचिवः सुचिरोषितः। तोषयैनं महार्हैश्च रत्नैर्विस्त्रैर्धनैस्तथा। पशुकाभिश्च सर्वाभिर्गवां दशशतेन च ये च मे कण्ठकालाय अकालापा कटकालापा ये च मे कटकालापा बहवो दण्डमानवाः।
नित्यस्वाध्याय शीलत्वान् नान्यत् कुर्वन्ति किञ्चन अलसाः स्वाधुकामाश्च महतां चापि सम्मताः तेषामशीतियानानि रत्नपूर्णानि दापय शालिवाः सहस्रञ्च द्वेषते भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे गोसहस्रमुपाकुरु मेखलीनां महासङ्घः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा नो नन्दीश्च नन्देच्छ कौसल्या मम दक्षिणां तथा द्विजातीस्तान् सर्वान् लक्ष्मणार्चित लक्ष्मणार्चय सर्वशः ततः पुरुषशार्दूलस्तद्धनं लक्ष्मणस्वयं यथोक्तं ब्राह्मणेन्द्राणाम् अदधाद्धनदो यथा अताब्रवीन् भाष्पगलस् तिष्ठश्चोपजीविनः सप्रदाय बहुद्रव्यम् एकैकस्योपजीवनं लक्ष्मणस्य च यद्वेश्म गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीविनम् उवाचेदं धनाध्यक्षं धनमानीयता मम ततोस्तधनमाजगृः सर्व एवोपजीविनः सराशि सुमहांस्तत्र दर्शनीयो ह्यदृश्यत ततः स पुरुषव्याघ्रस्तद्धनं समल सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्य कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गळो गार्ग्यस् त्रिजटो नाम वैद्विजः क्षतव्रतिर्वने नित्यं पालकुशलाङ्गली तं वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीत् ह्याह्यनं वाक्यं स्त्रीणां भर्ता हि देवता अपास्य पालं कुशलं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसे स भार्याया वच श्रुत्वा षटीमाच्छाद्य दुच्छताम् स प्रातिष्ठत पन्तानं यत्र रामनिवेशनम् भृग्वाङ्गिरः समं दीप्त्या त्रिजटं जन संसदि आपञ्चमाया कक्ष्याया नैतं कश्चिदवारयत् स राममासाद्य तदा त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहाबल क्षतवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तमुवाच ततो रामः परिहाससमन्वितं गवां सहस्रमप्येकं न च विश्राणितं मया परिक्षिप्पसि दण्डेन यावत्तावद्दवाप्स्यसे शाटीं परितः कट्यां सम्भ्रान्तः परिवेष्ट्य ताम् आविद्धय दण्डं चिक्षेप सर्वप्राणेन वेगतः सतीर्त्वा सरयूपारं दण्डयस्वकराञ्च्युतः गोव्रजे बहुसाहस्रे पपातोक्षणमसन्निधौ तं परिष्वज्य धर्मात्मा आतस्मात् सरयूतटात् आनयामासता गावान् स्त्रिचटस्याश्रमं प्रति उवाच च तदा रामस्तं गार्ग्यमभि सान्त्वयन् मन्युर्न खलु कर्तव्यः परिहासो ह्ययं मम इदं हि जितेजस्व यदुद्धरत्ययं तदेव जिज्ञासितुमिच्छया
इच्छता मया इदं हि तेजस्तव यद्दुरस् दुरत्ययं तदेव जिज्ञासुमिच्छता मया इमं भवानर्थम् अमभिप्राचोदितो वृणीष्व किं चेद परं व्यवस्यसि ब्रवीमि सत्येन न ते स्म यन्त्रणाम् धनं हि यद्यन्मम विप्रकारणात् भवत्सु सत्यक्रपतिपादनेन मया जितं चैव यशस्करं भवेत् ततः स भार्यस्त्रिजटो महामुनिर्गवामनीकं प्रति गृह्य मोदितः यशो बलप्रीति सुखोपभृम्य गृहिणीस्तदा अशिषः प्रत्यवदन् महात्मनः स चापि रामप्रतिपूर्णपौरुषो महाधनं धर्म बलैरुपार्जितं नियोजयामास सुहृज्जने चिरात् यतार्ह सम्मानवचः प्रचोदितः द्विजः सुहृद्भ्य सुहृद्भृ यजनो यथा तदा द्विजसुहृद्भृत्यजनो अथवा तदा दरिद्रभिक्षाचरणश्च यो भवेत् न तत्र कश्चिन्न बभूव तर्पितो यतार्ह सम्माननदानसम्भ्रमैः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे द्वात्रिंशः सर्गः।